व्रजे प्रसीदं नवनीतचौरं गोपाङ्गनानां चदुकुलचौरम् अनेकजन्माचितापापचौरं चौरगगण्यं पुरुषं नमामि। श्रीराधिकाय हृदयस्य चौरं नवम्बुधाश्यामलङ्कान्तिचौरं पादश्रितानां च समस्तचौरं चौरग्रगण्यं पुरुषं नमामि। आकिञ्चनीकृत्य पादाश्रितैः करोति भीषं पतिगेहैनं केनाप्यहो भीषणचौरैर्दृ दृष्टश्रुतो वा न जगत्त्रयेऽपि यदीयनामापि हरत्यशेषं गिरिप्रसारन् अपि पापराशिम् आश्चर्यरूपो ननु चौरैर्दृ दृष्टश्रुतो वा न माय कदापि धनं च मानं च ततेन्द्रियाणि प्राणश्च रुद्ध्वा मम सर्वमेव पालायसे कुत्र धृतोऽद्यचौरा त्वं भक्तिदाम्नासि माया निर्मोक्ता छिन्नत्सि घोरय्यमापाशबन्धं भीनत्सि भीमं भवपाशबन्धं छिन्नत्सि सर्वस्य समस्तबन्धं भिन्नत्सि भीमं भवपाशबन्धम् मन्मानसे तामसा राशिगौरे कारागृहे दुःखमाये निर्बधा लभस्व हे चौरहरे चिराये स्वचौर्यदोषोचितामेव दण्डम् व्रजे प्रसीदं नवनीतचौरं गोपाङ्गनानां चदुकुलचौरम् अनेकजन्माचितापापनाशम् अनेकजन्माचितापापचौरं चौरग्रगण्यं पुरुषं नमामि। कारागृहे वस सदा हृदये मदीये मद्भक्तिशापदृढबन्धनशीचलसिन् त्वं कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्वचौरहृदयान् मोचयामि। इति श्री बिल्वं मंगल ठाकुर विरचित चौराश्रकं सम्पूर्णम्। हरे कृष्ण कृष्ण कृष्ण